श्रीगोपालविंशतिः श्रीमान् वेङ्कटनातार्यः कविता किगकेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदाहृदि वन्दे वृन्दावनचरं वल्लवीजनवल्लभं जयन्ती सम्भवं दाम वैजयन्ती विभूषणं वन्दे वृन्दावनचरं वल्लवीजनवल्लभम् जयन्ती सम्भवं धाम वैजयन्ती विभूषणं वाचं निजाङ्गरसिकां प्रसमीक्षमाणः वक्त्रारविन्दविनिवेशितपाञ्चजन्यः वर्णतृकोणरुचिरे वरपुण्डरीके बद्धा सनो वल्लवचक्रवर्ती आम्नाय आस्राविलेक्षणमनुक्षणमन्दहासम् गोपालडिम्बवपुषम् कुहनाजनन्याः प्राणस्तनन्दयमवैमि परम् पुमांसम् आविर्भवद्वनिभृदाभरणम् पुरस्तात् आकुञ्चितैकचरणं निभृतान्यपादम् दध्नानिमन्तमुकरेण निबद्धतालं नाथस्य नन्दभवनेन वनीदनाट्यम् हर्तुम् कुम्भे विनिहितकरस्वादुहय्यङ्गवीनम् दृष्ट्वादामग्रहणचटुलां मातरम् जातरोषां पायादीषत्प्रचलितपदो नापगच्छन्न तिष्ठन् मिथ्यागोपः सपतिनयने मेलयन् विश्वगोप्ता व्रजयोषितपाङ्गवेदनीयं मधुराभाग्यमनन्यभोग्यमीडे वसुदेवदुस्तनन्दयम् तत् किमपि ब्रह्म किशोरभावदृश्यं परिवर्तितकन्दरं भयेन स्मितपुल्लाधरपल्लवम् स्मरामि विडपित्वनिरासकम् कयोश्चित् विपुलो लूकलकर्षकं कुमारं निकटेश निशामयामि नित्यं निगमान्तैरधुनाभिमृग्यमानम् यमलार्जुनदृष्टबालकेलीम् यमुना साक्षिकयौवनम् युवानम् पदवी विमुक्तेः अटवी सम्बुदमम्बुवाहयन्तीम् करुणां कारणमानुषीं भजामि अनिमेषनिषेवनीयमक्ष्णोः अजहद्यौवनमाविरस्तु चित्ते कलहायुतकुन्तलम् कलापैः करुणोन्मादकविभ्रमम् महोमे अनुयायि मनोज्ञवंशनालैः अवतु स्पर्शितवल्लवी विमोहैः अनघस्मितशीतलैरसौमाम् अनुकम्पासरिदम्बुजैरपाङ्गैः अदरायुतचारुवंशनालाः मकुटालम्बिमयूरपिञ्चमालाः हरिनीलशिलाविभाङ्गनीलाः प्रतिभाः सन्तु ममान्तिमप्रयाणे अखिलानवलोकयामि कालान् महिलाधीनभुजान्तरस्य यूनः अभिलाषपदं व्रजाङ्गनानाम् अभिलापक्रमदूरमाभिरूप्यं हृदिमुग्धशिखण्डमण्डनो लिखितः केन ममैष शिल्पिना मदनादुरवल्लवाङ्गनां वदनां भोजदिवाकरो युवा महसे महिताय मौलिना विनतेनाञ्जलिमञ्जनत्विषे कलयामि विमुग्धवल्लवी वलया भाषितमञ्जुवे न वे जयति ललितवृत्तिं शिक्षितो वल्लवीनां शिथिलवलयशिञ्जा शीतलैरस्ततालैः अखिलभुवनरक्षा गोपवेशस्य विष्णोः अधरमनिसुधायां वंशवान् वंशनालः चित्राकल्पश्रवशिकलयन्लाङ्गलीकर्णपूरं बर्होत्तं सस्फुरितचुकुरो बन्धुजीवं ददानः गुञ्जाबद्धामुरसिललितां धारयन् हारयष्टिं गोपस्त्रीणां जयति किवः कोपिकौमारहारी लीलायष्टिं करकिलसये दक्षिणेऽन्यस्य धन्यां हंसे देव्या पुलकरुचिरे सन्निविष्टान्यबाहुः मेघश्यामो जयति ललितो मेखला दत्त कुञ्जापीडस्पुरितचुगुरो गोपकन्या भुजङ्गः प्रत्यालीडस्तिमतिगतां प्राप्तगाटङ्कपालिम् प्रेयसीं प्रेक्षमाणः वस्त्रायन्त्रप्रनिहितकरो भक्तजीवातरव्यात् वारिक्रीडा वल्लवी वल्लभो नः वासो हृत्वा दिनकरसुता सन्निधौ लीलास्मे रोजयति जयति ललितामास्थितकुन्तशाखां सव्रीडाभिस्तदनुवसने ताभिरप्यर्थ्यमाने कामी कश्चित् करकमलयोरञ्जलिम् याचमानः इत्यनन्यमनसा विनिर्मितां वेङ्कटेशकविना स्तुतिम् पठन् दिव्यवेणुरसिकम् समीक्षते दैवतं किमपि यौवत प्रियम् इत्यनन्यमनसा विनिर्मितां वेङ्कटेशकविना पठन् दिव्यवेणुरसिकं समीक्षते दैवतं किमपि यौवत प्रियं कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः